शंकर महाराजस्य स्तवनम्। संतवर्य दत्तावतार श्री प्रभु शंकर महाराज, प्रथमं ते चरणौ वन्दामः वयं हे योगिराज। अतर्क्य लीलागाध महिमा अमर्यात्कार्यं, समाधिस्थो भूत्वापि ददाति भक्तानुभूतिम्। इष्टग्रामस्थानदेवताः अपि अस्माकं, सर्वदेवताः इमाः त्वमेवासि नूनम्। सकलदेवरूपेणापि त्वया दीयते दर्शनं, भवति ज्ञातः ते प्रचण्डः अधिकारोऽयम्। जगदशक्यं यद्यत्तत् तुभ्यमेव सुशक्यं, मानवो समर्थः ज्ञातुं यत्कः त्वम्। त्वया क्रियते पूर्णं यद्यत् नो धृतेष्टं मनसि, यद्यत् ते मनसि आयाति तत्कृत्वा दर्शयसि। भूतभविष्यवर्तमानः हस्तयोः तव, महाकालोऽयं बिभेति खलु पुरतः तव। पश्येत्त्वां स्मरेत्त्वां कुर्यात् ते दर्शनं, दैवात् विना सर्वमिदं न भवति सलीलम्। तव चरणनिष्ठा अस्माकं वर्धेत सततम्, दुष्कर्मभ्यः परावृत्ताः भवेम नित्यं वयम्। दृढचरणौ ते भक्तिभावेन जगत्यधराम वयं, न मोक्षामः कदापि वयं यद्यागतं मरणम्। नित्यं भवेत् स्मरणं पूजनं यद्देहोमग्नि भवेत्, शंकर महाराजस्य जयकारं मुखेन भवेत्। शंकर महाराजस्य जयकारं मुखेन भवेत्। शंकर महाराजस्य जयकारं मुखेन भवेत्। धन्यवादाः।